देवतानां गणौ द्वे उद्वौ तु ऋषिमन्त्राश्च ये स्मृताः मनोस्सुतोत्तमौजाश्च निकुशञ्जश्च वीर्यवान् सतानीको निरामित्रो वृषसेनो जयद्रथः भूरिद्रुमः सुवर्चाश्च दशत्वे ते मनोस्सुताः एकादशेधपर्याये तृतीयस्यान्तरे मनोः तस्य सप्त ऋषींश्चापि कीर्त्यमानान्निबोध मे हविष्मान् काश्यपश्चापि हविष्मान् यश्च भार्गवः तरुणश्च तथात्रेयो वासिष्ठस्त्वनघस्तथा अङ्गिराश्चोदधिष्णश्च पौलस्यो निश्चरस्तथा पुलहश्चाग्नितेजाश्च भाव्याः सप्तमहर्षयः ब्रह्मणस्तु सुता देवा गणास्तेषां त्रयस्मृताः संवर्तकः सुशर्मा च देवानेकः पुरुद्वहः क्षेमधन्वा दृढायुश्च आदर्शः पण्डको मनुः सावर्णस्य तु पुत्रा वै तृतीयस्य नवस्मृताः चतुर्थस्य तु सावर्णेन् ऋषीन् सप्त निबोध मे धृतिर्वसिष्ठपुत्रश्च अत्रेयः सुतपास्तथा अङ्गिरास्तपसो मूर्तिस्तपस्वी काश्यपस्तथा तपोसनश्च पौलश्च पौलहश्च तपोरविः भार्गवः सप्तमस्तेषां विज्ञेयस्तु तपो धृतिः पञ्चदेवगणाः प्रोक्ताः मानसां ब्रह्मणश्च ते देववायुरदूरश्च देवश्रेष्ठो विदूरतः मित्रवान् मित्रदेवश्च मित्रसेनश्च मित्रकृत् मित्रबाहुः सुवर्चाश्च द्वादशस्य मनोस्सुताः त्रयोदशेऽथपर्याये भाव्ये मन्वन्तरे मनोः अङ्गिराश्चैव धृतिमान् पौलस्यो हव्यपस्तु यः पौलहस्तत्वदर्शी च भार्गवश्च निरुत्सुकः निष्प्रकम्पस्तथात्रेयो निर्मोहः काश्यपस्तथा सुतपाश्चैव वासिष्ठः सप्तैते तु महर्षयः त्रय एव गणाः प्रोक्ताः देवतानां स्वयम्भुवा त्रयोदशस्य पुत्रास्ते विज्ञेयास्तु रुचेः सुताः चित्रसेनो विचित्रश्च नयो धर्मभृतो धृतः सुनेत्रः क्षत्रवृद्धिश्च सुतपा निर्भयो दृढः रोच्यस्येते मनोः पुत्राः अन्तरे तु त्रयोदशे चतुर्दशेधपर्याये भौच्यस्यैवान्तरे मनोः भार्गवो ह्यतिबाहुश्च सुचिराङ्गिरसस्तथा युक्तश्चैव तथात्रेयः शुक्रो वासिष्ठ एव च अजितः पौलहश्चैव अन्त्या सप्तर्षयश्च ते एतेषां कल्य उत्थाय कीर्तनात् सुखमेधते यशश्चाप्नोति सुमहद् आयुष्मांश्च भवेन्नरः अतीतानागतानां वै महर्षीणां सदा नरः देवतानां गणाः प्रोक्ताः पञ्च वै भरतर्षभा तरङ्गभीरुर्वप्रश्च तरस्वानुग्र एव च अभिमानी प्रवीणश्च जिष्णुसङ्क्रन्दनस्तथा तेजस्वी सुबलश्चैव भौच्यस्यैते मनोस्सुताः भौच्यस्यैवाधिकारो तु पूर्णं कल्पस्तु पूर्णये पूर्यते इत्येते नामतोऽतीताः मनवः कीर्तिता मया तैर्यं पृथिवीतात समुद्रान्ता सपत्तना पूर्णं युगसहस्रं तु परिपाल्य नराधिपा प्रजाभिश्चैव तपसा संहारस्तेषु भागसः इति श्री महाभारते अखिलभागे हरिवंशे हरिवंशपर्वणि मन्वन्तरवर्णनं नाम सप्तमोऽध्यायः समाप्तः सर्वं श्रीकृष्णार्पणमस्तु तत्स